भगवते वासुदेवाय। व्यास उवाच इति ब्रुवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः सूतं बह्वृचः शौनकोऽब्रवीत्। शौनक उवाच सूतसूतमहाभागवदनो वदतां वर कथां भागवतीं पुण्यां यदाह भगवाञ्छुगः। कस्मिन् युगे प्रवृत्तेऽयं स्थाने वा केन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहितां मुनिः। तस्य पुत्रो महायोगी समदृङ्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढजिवेयते। दृष्ट्वानुयान्तमृषिमात्मजमप्यनग्नं देव्यो ह्रिया परिदधुर्नसुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनो जगदुस्तवास्ति स्त्रीपुंभिदा न तु सुतस्य विविक्तदृष्टेः। कथमालक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलान् उन्मत्तमूकजडवद्विचरन् गजसाह्वये। कथं वा पाण्डवेयस्य राजऋषेर्मुनिना सह संवादः समभूत्तात यत्रैषा सात्वती श्रुतिः। स गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थे कुर्वंस्तदाश्रमम् अभिमन्युसुतं सूतप्राहुर्भागवतोत्तमम्। तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः। स सम्राट् कस्यवा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गायामनादृत्याधिराट् श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः। कथं स वीरः श्रियमङ्गदुस्त्यजां युवैषतोत्स्रष्टुमहो सहासुभिः। शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कलेवरम्। तत्सर्वं नः समाचक्ष्वपृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छान्दसात्। सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरेः। स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदिते रविमण्डले। परावरज्ञः स ऋषिः कालेन अव्यक्तरंहसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे। भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् अश्रद्धधानान् निःसत्त्वान् दुर्मेधान् ह्रसितायुषः। दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यद्दध्यो हितममोघदृक्। चातुर्होत्रं कर्मशुद्धं प्रजानां वीक्ष्य वैदिकम् व्यदधाद्यज्ञसन्तत्यै वेदमेकं चतुर्विधम्। ऋग्यजुस्सामाथर्वाख्या वेदाश्चत्वार उद्धृताः। इतिहासपुराणं च पञ्चमो वेद उच्यते। तत्रर्ग्वेदधरः पैलः सामगो जैमिनिः कविः। वैशम्पायन एवैको निष्णातो यजुषामुदा। अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः। इतिहासपुराणानां पितामेरो महर्षणः। त एतऋषयो वेदं स्वं स्वं यस्यन्ननेकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैर्वेदास्ते शाखिनो भवन्। त एव वेदा दुर्मेधैर्धार्यन्ते पुरुषैर्यथा। एवञ्चकार भगवान् व्यासकृपणवत्सलः। स्त्रीशूद्रद्विजबन्धूनां त्रयीनः श्रुतिगोचरा। कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह। इति भारतमाख्यानं कृपया मुनिना कृतम्। एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः।
सर्वात्मकेनापि यदा नातुष्यद्धृतयं ततः नातिप्रसीदद्धृतयः सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थजिदं प्रोवाच धर्मविद् धृतव्रतेन हि मया छन्दांसि गुरवोऽग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन ह्याम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादिस्त्रीशूद्रादिभिरप्युत तथापि बत मे दैह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इवा भाति ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां त एव ह्यच्युतप्रियाः तस्यैवमखिलमात्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागादाश्रमं प्रागुदाहृतं तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवन्नारदं सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।